अथ नवमोऽध्यायः ध्यानम् बन्धूककाञ्चननिभम् रुचिराक्षमालाम् पाशाङ्कुशौ जबरदाम् निजबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणम् त्रिनेत्र मर्धाम्बिके समनिशम् वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्या सरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेष्टाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकार शुम्भ यत्कर्माणि शुम्भसाति कोपनः। ऋषिर्वाच चकार कोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हाते स्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यमर्षमुद्वहन् आव्यधावनि शुम्भोऽथ मुख्यया सुरसेनया। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः समदष्टौष्ठपुटाः क्रुद्धा हन्तुम् देवीमुपाययोः। आजगाम महावीर्यः शुम्भोऽपि स्ववलैर्वृतः निहन्तुम् चनिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः। ततो युद्धमतीवासीत् देव्या सुमनि शुम्भयोः सर्वसमतीवोग्रम् मेघयोरिववर्षतोः। चिच्छेदास्तान् छरम् स्थाभ्यम् चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। निशुम्भो निशितम् खड्गम् चर्मचा सुप्रभम् अताडयन् मूर्नि सिंहम् देव्या वाहनमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणसिमुत्तमम् निशुम्भस्यासु चिच्छेद चर्मचाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेव शोशुरः तामप्यसद्विधा चक्रे चक्रेणाभिमुखागताम्। कोपाद् मातो निशुम्भोऽथ शूलम् जग्राह दानवः आयतमुष्टिपातेन देवी तचाप्य चूर्णयत्। आविद्याथ गदाम् सोऽपि शिक्षेव चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परशुहस्तम् त मायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणो गै रपातयत भूतले। तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे प्रातर्यतीव संक्रुद्धः प्ययौ हन्तुमम्बिकाम्। स रथस्थस्तथा त्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुल्यैर्व्याप्य शेषम् बभौ नवः। तमायान्तम् समालोक्य देवी शङ्खमवादयत ज्या शब्दम् चापि धनुषस चकारातीव दूषहम्। पूरयामास ककुभो निजघण्टास्वनेन च समस्त दैत्य सैन्यानाम् तेजोवध विधायिना। ततः सिंहो महानादैः त्याजिते भमहामदैः पूरयामास गगनम् गाम् तथैव दिशो दश। ततः काली समुत्पत्य गगनम् क्ष्मामताडयत कराभ्याम् तन्निनादेन प्राक्स्वनास्ते तिरोहिताः। अट्टाट्टहासम शिवम् शिवदूति चकारः तहि शब्दैरसुरास्त्रेषु शुम्भः कोपम् परम् ययौ। दुरात्मंस तिष्ठतिष्ठेति व्याजहरम्बिका यदा तदा जयेत्यभिहितम् देवैराकाश संस्थितैः। शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयन्ति बह्निकुटाभा सा निरस्ता महोल्कया। सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयन्तरम् निर्घातनिस्वरो घोरो जितवान् वनीपते। शुम्भमुक्तान्छरान् देवी शुम्भस्तत्प्रहितान्छरान् चिच्छेद स्वसरैरुग्रही शतशोऽथ सहस्रशः। ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् स तदाभिहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भः सम्प्राप्य चेतनामात्मकार्मुकः आजघानसरैर्देवीम् कालीम् केसरीणम् तथा पुनश्च कृत्वा बाहुना मयूतम् दनुजेश्वरः चक्रायुधेन दितिजस छादयामास चण्डिकाम्। ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेद तानि चक्राणि स्वसरहि सायकांस्ततान्। ततो निशुम्भ वेगेन गदामाधय चण्डिकाम् अव्यधावत वैहन्तुम् दैत्यस्येन समावृतः। तस्यापतदेवासु गदाम् चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलम् समाददे। शूलहस्तम् समायान्तम् निशुम्भमरार्दनम् हृदि बिभ्याद शूलेन वेगाविद्धेन चण्डिका। भिन्नस्य तस्य शूलेन हृदयान्निः स्थितोपराः महाबलो महावीर्यस तिष्ठेति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरस चिच्छेद खड्गेन ततो सावपतत भुवि। ततः सिंहसखा दोग्रम् दंष्ट्राक्षुण शिरोधरान् असुरांस्तांस्तथा काली शिवदूति तथा परान्। कौमारी शक्ति निर्भिन्नः केचिन्नेसुर् महासुराः ब्रह्माणि मन्त्रपूतेन त्वेनानि निराकृताः। माहेश्वरी त्रिशूलेन भिन्नः पेतुस्तथा परे बारहितुन्नघातेन केचिचूर्णीकृता भुवि। खण्डम् खण्डम् च चक्रेण वैष्णव्यदानवाः कृताः वज्रेण च इन्द्रियहस्ताग्रविमुक्तेन तथा परे। केचिद्विनेसुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चा परे काली शिवदूति मृगाधिपैः। ओम् जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भ नाम नवम। ओम श्री जगदम्बिकार्पणमस्तु।
अथ दशमोऽध्यायः ध्यानम्। ओम उत्तप्त हेमरुचिराम रविचंद्र बन्नी नेत्रां धनुस्सरयुताङ्कुशपाशशूलं रमेर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखां। ओम ऋषिर्वाच निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भ क्रुद्धब्रवीद्वचः बलावलेपाद्दुष्टे त्वां मा दुर्गे कर्ममावह अन्यसां बलमाश्रित्य युध्यसे याति मानिनी। देवी उवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्ट मय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्तदेव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासि तदाम्बिका। देवी उवाच अहं विभूत्या बहुभिरिह रूपैर्यदा सथिता तत्समृतं मयैकैव तिष्ठामि याजो स्थिरो भव। ऋषिर्वाच ततः प्रववृते युद्धं देव्यः शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम् सरवर्षैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमुद्भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जल्तानि दैतेन्द्रश तत्प्रतिघातकर्तृभिः। मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी बभञ्जलिलयैवोग्रहुङ्कारो चरणादिभिः। ततः सरसतैर्देवी माच्छादयत शोशुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेशुभिः छिन्ने धनुषि दैतेन्द्रश तथा शक्तिमथा ददे चिच्छेदा देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यनामधिपेश्वरः तस्यापतत एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः स्थितैर्बाणैश्च चर्मचार्ककरामलम्। हताश्वः स तदा दैत्यश छिन्नधनुर्विसारथिः जग्राह मुद्गरं घोरमम्बिका निदनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि स्वोऽभ्यधावतं मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः। देव्या स तं चापि सा देवी तलेनोरस्य तारयत् तल प्रहाराभिहतो निपपातमहितले स दैत्यराजः सहसा पुनरेव तथोत्थितः। उत्पत्य च प्रगृह्योचैर्देवीं गगनमाश्रितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुधं खे तदा दैत्य चण्डिका च परस्परं चक्रधु प्रथमं सिद्ध मुनि विस्मयकारकं ततो नियुधं सुचिरं कृत्वा तेनाम्बिकासः उत्पात्य भ्रामयामास शिक्षेप धरणीतले। स क्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायन्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यं पातया सूलेन वक्ष्यसि स गतासुः पवातोर्व्यं देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं शाब्दिद्वीपं सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत स्वास्थ्यमतिवाप निर्मलं चाभवन्नवः। उत्पातमेघः शोल्काये प्राग संस्थे सममयेयुः सरितो मार्गे वाहिन्यस तथा संस्तत्र पातिते ततो देवगणः सर्वे हस निर्भरमानसाः बभूभुर्निहते तस्मिन् गन्धर्वाल्लितं जगुः। अवादयंस्तथैवान्निन नृतुस्तापसरोगणः वभुः पुण्यस्तथा वाताः सुप्रभो बुद्धिवाकरः जज्वल्यसाग्नयः शान्ताः शान्ता दिग्जनितस्वनाः। ओम जय जय श्री मार्कण्डेय पुराणे सारुण्य मन्वन्तरे शुम्भ नाम दशमा। ओम।